अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीहयग्रीवाय नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। शान्ति शान्ति शान्तिः। अन्यदेवाः सम्भवात् इति शुश्रुमधीरायेनस्तद्विचचक्षिरे सम्भूतिं च विनाशं च यस्तद्वेदो भयगुंसः विनाशेन मृत्युं तीर्त्वा सम्भूत्यामृतमश्नुते। हिरण्मयेन पात्रेण सत्यस्यापिहितं मुखं तत्त्वं सत्यधर्माय दृष्टये भूषणेर्गयमसूर्यप्राजापत्यव्यूहरश्मिन् समूहते जोयते रूपं कल्याणतमं तत्ते पश्यामि। योऽसामसो पुरुषसोऽहमस्मि वायुरनिलममृतमथेदं भस्मान्तगुं शरीरम्। क्रतो स्मर कृतगुं स्मर कृतगुं स्मर अग्ने नय सुपथाराये अस्मान् विश्वानि देववयुनानि विद्वान् युयोध्यस्मज्जुहुराणमेनो भूयिष्ठान्ते नमभुक्तिं विधेम। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। शान्ति शान्ति शान्तिः। वेदास्तोतुं प्रवृत्ता यदनवधिगुणालक्ष्यदूरात् प्रत्यावर्तन्तसर्गस्थितिलयमखिलस्यास्य ये नामनन्ति स्थान
स्थाने दिव्येक्षरे यो निवसति सततं नित्यमुक्तानुशक्तः सोऽयं कृष्णः कृपालुः स्वयमवति निजान् स्वामिनारायणो नः विश्वात्मानमनन्तं व्याकृतदेवादिविविधभेदं तं कल्याणगुणनिकेतं कृष्णं वन्देऽक्षराक्षरातीतम् चरणसरोजे सहजानन्दस्य भगवतः साक्षात् श्रुतिशिरसामधुना तनोमि विवृतिं सुबोधिनीं सरलाम् सर्जयति विश्वव्यापिकर्मभिरखिलैः समाराध्यः अनवद्यमङ्गलगुणो विचित्रशक्तिश्रुतश्रुतिषु असो यः पुरुषः पूषा येन व्याप्तमिदं जगत् स ईशः सत्यधर्मैकदृष्टयेन स्तमो क्रियात्। ईशावास्योपनिषदि गोपालानंद स्वामी विरचित सुबोधिनी भाष्यस्य अवलोकनम् तत्र च मंगलाचरणं द्वयोः मंगलाचरणश्लोकयोः अर्थानुसन्धानं विहितम्। इदानीं तृतीयोऽयं श्लोकः मंगलाचरणश्लोकः स्मृत्वा चरणसरोजे सहजानन्दस्य भगवतः साक्षात् श्रुतिशिरसामहमधुना तनोमि विवृतिं सुबोधिनीं सरलाम्। प्रतिज्ञां करोति। संकल्पः प्रकाशितः भवेत्। प्रकाश्य यदा संकल्पः भवति, प्रतिज्ञा भवति, तदानीमेव प्रतिज्ञातं यत् कार्यं वर्तते तत् परिपूरयितुं यतमानः भवति। तदपि साक्षात् भगवतः सम्मुखे संकल्पं करोति चेत् भगवानेव तत् कार्यमपि परिपूरयति। यः व्यक्ति इष्टदेवस्य भगवतः सहजानन्दस्य प्रणामादिकं विधाय तदीय आज्ञां प्राप्य अग्रे प्रतिज्ञां करोति। सहजानन्दस्य भगवतः साक्षात् चरणसरोजे स्मृत्वा स एव कृष्णः इदानीम् अत्र अस्मिन् कलौ युगे सहजानन्दरूपेण भुवि अस्मन्मङ्गलार्थम् अस्मन्मार्गदर्शनार्थं सत्पथप्रदर्शनार्थम् अवततार। सहैव अस्मत्पुरतः वर्तते। अतः तस्य यतोहि गोपालानन्दस्वामिनः महाराजस्य काले एव आसन्। अतः वदन्ति भगवतः सहजानन्दस्य साक्षात् सहजानन्दस्य भगवतः स तु कृष्णः आसीत्। ततः पूर्वं रामरूपेण आसीत्। इदानीं तु साक्षात् सहजानन्दरूपेण अत्र विराजमानः वर्तते। तस्य चरणसरोजे स्मृत्वा तस्य भगवतः इष्टदेवस्य श्री स्वामिनारायणस्य चरणारविन्दसंस्मरणपुरस्सरं तस्य दर्शनपुरस्सरं तदनुज्ञाम् अवाप्य अहम् एतत् करोमि इति प्रतिज्ञां करोति। किमिति? अहं
अधुना श्रुतिशिरसां श्रुतेः शिरः वेदस्य अन्तभागः वेदान्तः उपनिषत् श्रुतेः शिरोभागः उपनिषत् उपनिषदां श्रुतिशिरसां केवलं केनोपनिषदः न सर्वासामपि उपनिषदाम् अतः श्रुतिशिरोरूपेण विद्यमानानां च उपनिषदां व्याख्यानं कथं विवरणरूपं व्याख्यानं किमपि तत्र विद्यमानम् अधिकादधिकरूपं किमपि व्याख्यानादिकं वाक्यार्थादिकं वा अन्यत् किमपि वा अहम् अत्र वक्तुं न प्रवृत्तः केवलम् उपनिषद्विवरणं करोमि। किमर्थं कर्तव्यं? विवरणं तु अस्त्येव खलु। बहवः पूर्वजाः उपनिषद्व्याख्यानादिकं कृतवन्तः खलु। अद्वैतिनां व्याख्यानं वर्तते, द्वैतिनां व्याख्यानं वर्तते, एवम् अन्येषां च वर्तते। भगवद्रामानुजार्यसम्प्रदाये रङ्गरामानुजस्य वर्तते। ईशावास्योपनिषदः साक्षात् वेङ्कटनाथस्य वेदान्तदेशिकस्य व्याख्यानं वर्तते। ततोपि विवरणं किमर्थं कर्तव्यम्? यत् सर्वं वर्तते, सन्देहो नास्ति। तत्र अधिकादधिकाः वाक्यार्थविशेषाः एवम् अन्ये च अर्थाः किञ्चिदिव जटिलरूपेण विवृताः उपपादिताः, यत्र छात्राणां विद्यार्थिनां कृते सारल्यं न भवति, सरलता न भवति। अतः अहं तेषां कृते बोधोपकाराय बोधरूपः उपकारः भवेत्, तदर्थम् अहम् इदं विवरणं विवृतिं सरलां करोमि, सरलां विवृतिं करोमि। केवलं सरलार्थं ब्रवीमि येन एतेषां कृते बोधो भवेत्। सिद्धान्तानुगुण अर्थावबोधः सरलरूपेण उपनिषत्सु प्रतिपादितरीत्या भवेत् इति धिया अहं श्रुतिशिरसां विवृतेः नामापि आयच्छत् सुबोधिनी। सुष्ठु बोधः यस्याः परस्तात् सा सुबोधिनी नाम तादृशी एषा विवृतिः व्याख्या, सरला व्याख्या। अतः तां विवृतिम् अहं तनोमि। तदपि अहं मन्मुखारविन्दात् किमपि ब्रवीमि इति न। यत् पूर्वजैः उक्तं तदेव तनुविस्तारे विस्तारयामि। यदा विस्तारः भवति, सरलार्थस्य विस्तारः भवति, तदानीं लघु लघु छात्राणां कृते, प्रविविक्षूणां कृते वेदान्त अर्थ तत्व अवबोधनार्थं प्रवृत्तानां कृते, इदमिदानीं प्रवृत्तानां कृते, छात्राणां कृते सुष्ठुबोधः भवेत्। अतः तादृशीं सुबोधिनीम् अहं तनोमि, विस्तारयामि इति साक्षात् स्वकार्यस्य प्रतिज्ञां करोति अत्र आचार्यः गोपालानन्दस्वामिवर्यः। स्मृत्वा चरणसरोजे सहजानन्दस्य भगवतः साक्षात् श्रुतिशिरसामहमधुना तनोमि विवृतिं सुबोधिनीं सरलाम्। स्मृत्वा चरणसरोजे सहजानन्दस्य भगवतः साक्षात् श्रुतिशिरसामहमधुना तनोमि विवृतिं सुबोधिनीं सरलाम्। एवञ्च प्रतिज्ञामकरोतु। ग्रन्थस्य आदौ तस्य अनुबन्धः निर्देष्टव्यः। अनुबन्धचतुष्टयम् इत्येवं रूपेण भवति। किं किमस्ति अनुबन्धचतुष्टयम्? अनुबन्धचतुष्टयं किम्? अनुबध्यन्ते
इति अनुबद्धाः केते विषयः प्रयोजनम् अधिकारी सम्बन्धः कः विषयः प्रतिपाद्यते इति प्रकाशनीयः श्रुतिशिरसा महामधुना विवृतिं सरलामित्यवोचत् अतः श्रुतिशिरः वेदान्तः उपनिषत् एव विषयः इति ज्ञायते प्रयोजनं किम् सुबोधिनी इति नाम दत्तं सरलां विवृतिम् इत्येवं रूपेण अबोधयत् अतः सरलविवृतिः सरला विवृतिः इति चेत् अत्यन्तसरलार्थप्रकाशः छात्राणां कृते यथा सुबोधः भवेत् तथा तदेव प्रयोजनम् अधिकारिणः के ये सरलसुबोधं वाञ्छन्ति ते एव अधिकारिणः ये परं सम्प्रदाये विद्यमानाः अधिकारिणः उपनिषदां सरलसुबोधं सम्प्रदायानुगुणं विशिष्टाद्वैतसिद्धान्तानुगुणं वाञ्छन्ति अध्येतुम् अभिलषन्ति ते छात्राः विद्यार्थिनः अधिकारिणः सम्बन्धस्तु ऊह्यः प्रतिपाद्यः विषयः प्रतिपादकः ग्रन्थकर्ता अध्येतारः छात्राः अध्येयः विषयः अध्येतृ अध्येयभावः प्रतिपाद्य प्रतिपादकभावः इत्यादयः सम्बन्धाः तत्र ऊह्याः विवेचनपुरस्सरम् अवगन्तव्याः यावत्पर्यन्तम् अनुबन्धचतुष्टय निर्देशो न भवति तावत्पर्यन्तं तद्ग्रन्थ अध्ययने तदवलोकने प्रवृत्ताः न भवन्ति अतः अनुबन्धचतुष्टय प्रकाशनं तु कर्तव्यमेव यत्किमपि कार्यं भवतु लोकेपि एवमेव खलु किमपि एकं माल् निर्मितं चेत् तद् माल् निर्मितस्य तस्यापि किमपि प्रयोजनं स्यात् विषयः स्यात् तत्र कस्य विषयस्य व्यापारः क्रियते इत्यपि लिखितं भवति के तत्र अन्तः आगन्तुं शक्नुवन्ति इत्यपि ज्ञायते येषां कृते तद् वस्तु अपेक्षितं ते तत्र गच्छन्ति सर्वे तु न गच्छन्ति बहुत्र मध्ये मार्गे किमस्ति तत् सिमेण्ट् इत्यादि दुकान् आपणादिकं भवति परन्तु तत्र वयं गच्छामः वा न गच्छामः यतोहि अस्मत् कृते तत् अपेक्षितं नास्ति ये अपेक्षन्ते ते एव गच्छन्ति ते एव व्यापारादिकं कृत्वा व्यवहारं कृत्वा तत् स्वीकृत्य आगच्छन्ति यस्मिन् कस्मिन्नपि कार्ये विषयप्रयोजनसम्बन्ध अधिकारिणां निर्देशो न भवति यथा निर्देशो भवेत् तथा तस्य नाम भवेत् तथा तत्र मङ्गलाचरणं भवेत् तथा तत्र आदौ निर्देशः भवेत् एवम् आदौ अपि ग्रन्थकारः कः योगिराट् मुनिवर्यः गोपालानन्दस्वामिवर्यः स्पष्टरूपेण निगदति श्रुतिशिरसा महमधुना तनोमि विवृतिं सुबोधिनीं सरलाम् अतः सुबोधिनी सरला भगवतः अनुग्रहेण मया परिपूर्यमाणा भवति अतः तदर्थं ये अधिजिगमिषवः भवन्ति अध्येतुमिच्छवः भवन्ति ते अत्र प्रवृत्ताः भवितुमर्हन्ति इति आदौ एव निर्दिश्य अग्रे व्याख्यानार्थं प्रवृत्तो भवति श्रुतिशिरसाम् इत्युक्तत्वात् श्रुतिशिरोभूता उपनिषत् उपनिषत् मध्ये दशोपनिषदः प्रधानाः यद्यपि अष्टोत्तरशतोपनिषदः वर्तन्ते इतोप्यन्ये अधिकाः अपि सन्ति परन्तु तन्मध्ये दशोपनिषदः प्रधानाः मुख्याः प्रमुखाः ईशकेन कठप्रश्न मुण्डमाण्डूक्यतित्तिरिः ऐतरेयञ्च छान्दोग्यं बृहदारण्यकं तथा इति च प्रसिद्धा कारिका अपि वर्तते सङ्ग्रहश्लोकोऽपि वर्तते तत्र प्रथमा उपनिषत्
ईशोपनिषत् ईशोपनिषदः नाम ईशावास्योपनिषत् एषा उपनिषत् ईशावास्यम् इति पदेनैव आरभ्यमानं भवति अतः ईशावास्योपनिषत् इत्युक्तं है न ईशोपनिषत् इति उच्यते चेत् ईशशब्देन आरम्भो भवति ईशावास्योपनिषत् इत्युच्यते चेत् ईशावास्यशब्देन आरम्भः भवति अस्याः उपनिषदः अतः एषा उपनिषत् ईशावास्योपनिषत् ईशावास्यम् इत्यस्य अर्थमपि पश्यन्तु ईशा भगवता ईश्वरेण परमपुरुषेण वास्यम् आवास्यं व्याप्यं सर्वमपि ईशावास्यम् ईश्वरेण परमपुरुषेण वस्यमानमिदम् यतोहि भगवान् सर्वत्रापि वसति अत एव सः वासुदेवः वसति सर्वत्र वसति कः वासुदेवः श्रीकृष्णः भगवान् न केवलं वसति सर्वं स्वस्मिन् अधिवासयति अपने में सबको रखते हैं स्वयं सब में रहते हैं एतद् अघटित घटना सामर्थ्यम हम कहीं भी रह पाएंगे हम कहीं एक दो को कुछ को हमारे में रख भी सकते हैं परंतु सब कुछ को अपने में रखना सब में अपने को रहना यह मुमकिन नहीं है हमारे में केवलम परम पुरुषे परमात्मनि तस्मिन् ईश्वरे परे ब्रह्मणि एव तत् शक्यम् अतः सः वासुदेवः वसति सर्वं स्वस्मिन् अधिवासयति इति वासुदेवः अतः वासुदेव शब्दस्य अर्थं एषा उपनिषत् ब्रवीति अतः एषा उपनिषत् वासुदेवोपनिषत् सा एव उपनिषत् ईशावास्योपनिषत् तस्याः ईशावास्योपनिषदः व्याख्यानं कर्तुम् आरम्भं करोतु उपनिषत् कुत्र भवति उपनिषत् श्रुतीनाम् अन्तिमो भागः तर्हि पूर्वभागाः के का भवति पूर्वं संहितायाः उपनिषदां पूर्वभागः कः भवति संहिता आरण्यकं है ना ब्राह्मणं संहिता ब्राह्मणम् आरण्यकम् अनन्तरं च उपनिषत् इत्येवं रूपेण भवति एवं खलु अतः उपनिषत्तु अन्तिमो भागः परन्तु एषा ईशावास्योपनिषत् किं वेदे आयाति कस्मिन् वेदे आयाति शुक्लयजुर्वेदे आयाति शुक्लयजुर्वेदः कति विधः द्विविधः किमिति शुक्लयजुर्वेदः द्विविधः काण्वशाखा एवञ्च माध्यन्दिनी शाखा या च माध्यन्दिनी शाखा अत्र सर्वत्रापि व्याप्ता अपरा शाखा काण्वशाखा काण्वशाखायां माध्यन्दिनी शाखायाम् इति उभयत्रापि एषा उपनिषत् आयाति कुत्र आयाति इति चेत् आरण्यक अनन्तरं न आयाति उपनिषत् इति चेत् किम् उप समीपे निषीदति इति उपनिषत् कस्य समीपे परमात्मनः परब्रह्मतत्त्वस्य समीपे निषीदति निःशेषेण तिष्ठति निःशेषेण अस्मान् स्थापयति हम जब इस उपनिषद को पठन करेंगे अध्ययन करेंगे तो हमें ये उपनिषद ले जाके भगवान के नज़दीक में बिठा देते हैं मैंने वहाँ तक ले जाएगा हमें परमात्म स्वरूपम अस्मत्कृते अवगमयति इत्यर्थः
इसलिए ना वासुदेव शब्दार्थ इसमें आता है। ये कहीं भी हो, भगवान के नजदीक में ले जाने वाले वाक्य है तो वो उपनिषद है। वेद का अंत भाग में ही होना ऐसा कोई नियम नहीं है। ये जो ईशावास्य उपनिषद है, ये शुक्ल यजुर्वेद का माध्यन्दिनी शाखा और काण्व शाखा दोनों में संहिता के ही अंत भाग में आ जाता है। संहिता के अनंतर ब्राह्मण है, ब्राह्मण के बाद आरण्यक है, आरण्य के बाद उपनिषद आता है। परंतु अत्र एषा उपनिषत् संहितायाः एव अंतभागे भवति। शुक्लयजुर्वेदः तत्र संहिता 40 अध्यायात्मकः, 40 अध्यायात्मिका। ये 40 अध्यायः ईशावास्य अंतिम अध्यायः। अतः एषा उपनिषत् संहितान्तोपनिषत् उपनिषत् नास्ति। नाम आरण्यकस्य अन्तभागे नायाति, अपि तु संहितायाः एव अन्तभागे आयाति। अतः एषा उपनिषत्, यथा एषा उपनिषत् ईशोपनिषत्, ईशावास्योपनिषत्, वासुदेवोपनिषत्, तथा एषा उपनिषत् संहितान्तोपनिषत्। संहितायाः अन्तभागे आयाति एषा उपनिषत्। 40 अध्यायः। तो ये एक ईशावास्योपनिषद अध्ययन कर लिए तो शुक्ल यजुर्वेद का एक अध्याय कंठस्थ हो गया। अंतिम अध्यायः कंठस्थः, सस्वरः समागतः, अर्थानुसन्धानमपि कुर्मः, भाष्यानुगुणम् अध्ययनमपि कुर्मः। अतः एषा उपनिषत् संहितान्तोपनिषत्। आदौ एव योगिराट् गोपालानन्दस्वामिवर्यः अस्याः उपनिषदः साररूपम् अर्थमपि संगृह्य कारिकाद्वयेन श्लोकद्वयेन प्रकाशयति। यः अस्याम् उपनिषदि प्रतिपाद्यो भवति सः वासुदेवः, सः जयति, सः जयं प्राप्नोति, मङ्गलं प्राप्नोति, पूर्णरूपेण जगतीतले विजयं प्राप्नोति। यतोहि सः वासुदेवः, यतोहि सः वासुदेवः सर्वत्र वसति, सर्वं स्वस्मिन् अधिवासीति, उसको जय होना ही है। स जयति विश्वव्यापी, सः विश्वव्यापी ईशावास्यमिदं जगत्। विश्वं, जगत् शब्दः विश्वपर्यायः। जगतीतले यद्यद् वर्तते तत्सर्वं विश्वं, है ना। विश्वव्यापी सः वासुदेवः जयति, कर्मभिरखिलैः समाराध्यः, कुर्वन्नेवेह कर्माणि जिजीविषेच्छतगुं समाः, एवं त्वयि नान्यथेदोऽस्ति, न कर्म लिप्यते नरे। आपको पूरा जीवन काम करते ही रहना है ना। कुर्वन्नेवेहि शतकुं समाः, 100 साल ही जीवन है हमारा, उससे ऊपर तो होंगे नहीं, होंगे तो 1-2 होंगे। जितना जीवन हमें यहाँ रहना है तब तक हमें कुर्वन्नेवेह कर्माणि आश्रमोचितानि वर्णोचितानि दायित्वादागतानि परंपरागतानि आचार्य संप्रदाय अनुरक्तानि च निखिलानि कर्माणि अस्माभिः अवश्यं विधेयानि कर्तव्यानि। उससे कहीं भाग नहीं सकते हैं।
कर लिए इसलिए उसमें से आप चिपक जाएंगे, ऐसा तो है ही नहीं। न कर्म लिप्यते नरे, क्यों नहीं लिप नहीं होता है? ये तो ही यद्यत् कर्म वयं कुर्मः तत्कर्म संप्रदायानुगुणं शास्त्रानुगुणं विधिवत् भगवद आराधन रूपं कुर्मः। जब तक हम हमारा फल इच्छा से करेंगे तब लेपन होगा, लिप्त हो जाएंगे, चिपक जाएंगे, फिर यहाँ आना पड़ता है। करना तो है ही, लिप्त नहीं होना वैसा करना है तो भगवद आराधन रूपम सेवा रूपम कैंकर्य रूपम कर्तव्यम। तदानीं न कर्म लिप्यते नरे। कितना अच्छा तंत्र बोल दिया। करो, करने से बच नहीं सकते हैं, करना ही पड़ेगा, परंतु भगवद आराधन रूपम करो तो न कर्म लिप्यते नरे। अतः स्पष्टम उपपादयति अखिलैः कर्मभिः सह आराध्यः अर्च्यः। अर्चनां कुर्मः वयं। केन अर्चनां कुर्मः इति कर्मभिः अर्चनां कुर्मः। नित्यकर्म, नैमित्तिकं कर्म, प्रायश्चित्तरूपं कर्म, काम्यं कर्म यद्यद् वर्तते तैः सर्वैः अपि यज्ञयागादिभिः निखिलैः अपि कर्मभिः सेवारूपैः अपि निखिलैः अपि कर्मभिः भगवतः एव आराधनं कुर्मः। सः आराध्यः, सः परमपुरुषः परमात्मा, सः आराध्यः कृष्णः आराध्यः, यः अस्मिन् कलौ युगे अवततार सः आराध्यः, साक्षात् इष्टदेवः आराध्यः। इसलिए कोई भी सेवा ले सकते हैं। भारत में एक ही देश में ऐसा हो सकता है, जनता जनार्दन सेवा ऐसा भाव हो ना, वो भाव से हो जाएगा तर्हि सा सेवा भी भगवद आराधन रूपा भवति। कर्मभिरखिलैः आराध्यः अनवद्य मंगलगुणो विचित्रशक्तिश्रुतश्रुतिषु। सः अत्र श्रुतौ कथं श्रुतः चेत् विचित्रशक्तियुक्तः श्रुतः। अस्य शक्तिः एव विचित्रा। का विचित्रशक्तिः? इदमिदानीम् उक्तं खलु, अघटितघटनासामर्थ्यं तस्य सर्वत्र व्याप्य वर्तते, सर्वं स्वस्मिन्नेव अधिष्ठानरूपेण स्थापयति। तत्तादृशं तदीयम् अघटितघटनासामर्थ्यं तदेव विचित्रा शक्तिः। सा विचित्रशक्तिः श्रुतौ श्रुतं श्रुतिषु श्रुतः, वेदेषु श्रुतः, वेदेष्वेव श्रुतः। कर्मणापि आराध्यः स एव, ज्ञानेनापि आराध्यः स एव इत्येवं रूपेणापि श्रुतौ श्रुतिषु श्रुतः। किञ्च एषः मङ्गलगुणः इति श्रुतः, कल्याणगुणः इति श्रुतः। न केवलं कल्याणगुणः, अवद्यरहितः इत्यपि श्रुतः, दोषरहितः इति। न अवद्यं यस्मिन् सः अनवद्यः। मङ्गलाः एव गुणाः यस्मिन् सः मङ्गलगुणः। नाम परमपुरुषः परमात्मा यः अयम् ईशः वासुदेवः, सः हेयप्रत्यनीकः समस्तकल्याणगुणाकरः इति श्रुतौ श्रुतिषु श्रुतः। श्रुतिषु यः
हेय प्रत्यनीकः समस्तकल्याणगुणाकरः इत्येवं रूपेण श्रुतः सः जयति, सः विजयं प्राप्नोति, तत्कृते मंगलम भवति। भगवान को भी मंगल कीर्तन करते हैं, वही साधु का स्वरूप है। मंगल हो इत्येवं रूपेण वदन्ति खलु। आप ही मंगल देने वाले हैं, परंतु उनको मंगल हो इत्येवं। जयो भवतु। इसलिए हमारे संप्रदाय में भी सब जगह में आया है, कोई बात शुरू करेंगे तुरंत जय श्रीमन्नारायण, जय श्री स्वामीनारायण, जय श्री कृष्ण, जय श्री राम, यही आता है ना। तत्कृते जयो भवतु, ईश्वरस्य कृते, परमपुरुषस्य कृते, परमात्मनः कृते तत्कृते जयो भवतु। तत्कृते जयः इति चेत् सर्वेषां कृते जयः। नाम तदीय वाणी विलासः, तदीय व्यवस्था, तदीय योजना, तदीय मंगल कामना, तदीय व्यवस्था योजना सर्वापि पूर्णरूपेण जयं प्राप्य अग्रे सरति चेत् विश्वस्य कृते एव मंगलं भवति। इसका प्रचार करने के लिए ही विश्व मंगल महोत्सव है ना, अन्यथा किमर्थं तदपेक्षितम्? ईश्वरस्य गुणगानार्थम्, ईश्वरं सर्वेषां कृते परिचाययितुमेव एषः उत्सवः। केचन श्रीराममुपादाय उत्सवं कुर्वन्ति, अन्ये केचन श्रीकृष्णमुपादाय उत्सवादिकं कुर्वन्ति, अन्ये केचन स्वस्वसम्प्रदायानुगुणं भगवन्तं श्रीस्वामिनारायणम् उपादाय उत्सवादिकं कुर्वन्ति। तदुत्सवद्वारा तं परमात्मानं, परमपुरुषं, ईश्वरं, भगवन्तं, परब्रह्मतत्त्वं यद्वर्तते तं जगति पूर्णरूपेण व्याप्य परिचाययति। स तु व्याप्य वर्तते एव। हम उत्सव करेंगे या नहीं करेंगे वो तो सब जगह में व्याप्य है ही, परंतु तदीय व्याप्यता अस्मत्कृते सुबोधरूपेण अवगतः भवेत्। हम सहज समझेंगे तो ही ना उसका लाभ। हमें समझाने के लिए ही ये सब उत्सवादिकम, एतत् सर्वम् अध्ययनादिकम, एतत् सर्वं ग्रंथरचनादिकम सर्वं तदर्थमेव। प्रत्येकापि प्रवृत्तिः भगवत् स्वरूप अवगमनार्थमेव। हमारा जीवन भी इसलिए ही सः कोऽपि भवेत्, ब्रह्मचारी भवेत्, क्षत्रियो भवेत्, वैश्यो भवेत्, गृहस्थः भवेत्, वानप्रस्थो भवेत्, सन्यासी भवेत्, सर्वस्यापि जीवनं तदर्थमेव। केचन स्वयं ईश्वरं विज्ञाय अन्येषां कृते अपि ईश्वरस्य स्वरूपं विज्ञापयन्तः, प्रचारं कुर्वन्तः, अटन्तः इतस्ततः भ्रमन्ति, परन्तु केचन स्वतः अध्ययनं कुर्वन्ति, अवगच्छन्ति। एवं सर्वमपि तदर्थमेव। अतः सः परमपुरुषः विश्वव्यापी जयति। स जयति विश्वव्यापी कर्मभिरखिलैः समाराध्यः, अनवद्यमङ्गलगुणो विचित्रशक्तिश्रुतश्रुतिषु। तदग्रे असौ यः पुरुषः पूषा ईशः सत्यधर्मेकदृष्टयेन स्तमोऽनुयात्। असौ यः पुरुषः पूषा पूषन्नेकर्षयमसूर्यप्राजापत्यव्यूह रश्मीन् समूह तेजः। असौ यः पुरुषः पूषा, सः यः पूर्वस्मिन् श्लोके प्रतिपादितः सः ईश्वरः, परमपुरुषः, परमात्मा, सः पूषा।
पूषा नाम प्रकाशः। पूषा प्रकाशः एव एकमेव स्वरूपं यस्य सः पूषन्। सूर्यः, सूर्यस्य कृते अन्यत् किमपि स्वरूपं वक्तुं शक्यते वा? केवलं प्रकाशः एव। कई बच्चों को बोलेंगे सूर्य को आप चित्र में करो तो तुरंत एक गोल लगा के उसमें किरण डाल, किरण डाल दिया तो प्रकाश हो गया और कुछ नहीं। प्रकाश एव स्वरूपं यस्य सः पूषन् पूषा सूर्यः। यथा प्रकाशः एकमेव स्वरूपं सूर्यस्य अत्र भाति, दीपस्य अत्र भाति, तथा प्रकाशः एक एव स्वरूपविशेषः परमपुरुषस्य। परमात्मा उपरिष्टात् अधस्तात् सर्वतः एकैक अवयव दर्शनेपि सर्वत्रापि प्रकाशे है ना। उसका दर्शन कहीं भी कीजिए, पीछे से कीजिए, आगे से कीजिए, ऊपर से कीजिए, नीचे से कीजिए, नखमणि देखो, चक्षुष देखो, केवलं चक्षुषी एव प्रकाशः इति नास्ति। उनका गला देखा तो भी प्रकाश है, कान देखा तो भी प्रकाश है। एवं रूपेण प्रकाशैक स्वरूपः सः परमात्मा परमपुरुषः पूर्णपुरुषोत्तमः। तदेव उपपादयति श्रुतौ पूषन्नेकर्षे। पूषन्नेव प्रकाशेव स्वरूपम्, अतः सः यदि अस्मत्कृते प्रकाशं यच्छति तदानीमेव वयं तस्य स्वरूपं द्रष्टुं शक्नुमः, है ना। यावत्पर्यन्तं प्रकाशस्वरूपः परमात्मा प्रकाशं नानुगृह्णाति तावत्पर्यन्तं वयं तं परमपुरुषं न अवलोकयितुं शक्नुमः। भगवान का दर्शन होने के लिए भगवान ने ही दिया गया प्रकाश, अनुग्रह चाहिए। जब तक वो अपने को नहीं दिखाएगा तब तक हम उनका दर्शन नहीं कर पाएंगे। जब तक सूर्य स्वयं अपने को नहीं दिखाएगा तब तक हम प्रपंच में कुछ भी नहीं देख पाएंगे। सह नः तमः ह्रियात्, यावत्पर्यन्तं सः स्वतः प्रकाशरूपेण अस्मत्पुरतः आगत्य तमोहरणं न करोति तावत्पर्यन्तं वयं जगति विद्यमानं निखिलमपि कथं पश्यामः। सूर्यः उदेति अतः प्रपञ्चदर्शनं भवति। भवान् अहं एतत् तत् एतत् यन्त्रं मोबाइल यंत्रं पुस्तकम् इति सर्वं जानीमः, देशं विदेशादिकं जानीमः, टिकेट करके चले भी जाएंगे। प्रकाशः एव नास्ति चेत् तमोहरणं न भवति, अतः द्रष्टुं न शक्नुमः। अंधा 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 पूरा, अंधेरा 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 पूरा, इसलिए सब अंधा अंधे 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 ही रहेंगे। भगवान स्वयं पूषन् स्वरूपः सः प्रकृष्टप्रकाशः अस्माकं पुरतः आगत्य स्वां विस्तारयति। अतः तदनुग्रहेणैव तदीयप्रकाशेनैव जगतीतले विद्यमानम् इदमपि सर्वं तमोरूपम् इत्येवं रूपेण मत्वा सर्वं परित्यज्य केवलं तं भगवन्तं पूर्णपुरुषोत्तमम् आश्रित्य वर्तामहे। जब तक वो हमें नहीं दिखाएगा तब तक हम यहाँ प्रपंच में ही भटकते रहेंगे। सत्य है नहीं? तथैव वदन्ति योगीराज, उनको क्या कमी था? विद्वद्धौरेयः, उसका वैदुष्य को तो साक्षात सहजानंद महाराज स्वयं भगवान भी उनका क्या वो स्तुति करते थे, उनका तारीफ करते थे। इतना वैदुष्य उनका और इतना योग शक्ति, इतना योग शक्ति थे तो भी वो अपने को भगवान का चरणारविंद में समर्पित कर दिए।
एक ब्राह्मण दूसरे ब्राह्मण के नीचे नहीं रहता है। ये योगीराट होते हुए भगवान के चरण में आ गए। हम सब कहाँ के? साक्षात योगीराट ही उनका चरण में आ गए। मैंने हम सब कहाँ के? आजकल तो एक सतगुरु के चरण में भी एक शिष्य नहीं आते। थोड़ा कुछ उछल गए तो अपना विराट स्वरूप दिखाते हुए निकल जाते हैं। अपने को विराट समझते हैं, परंतु परमात्मा कीदृशः इति तदीयं स्वरूपं विस्तार्य अत्र यथा उपपादितं तथैव दर्शयन्ति। असौ सः पूर्वम् उपपादितः सः पूषा स्वकीय प्रकाशेनैव सर्वत्र व्याप्य विद्यमानः वर्तते। व्याप्य विद्यमानः सन् तस्य तस्य स्वरूपम् अस्मत् कृते अवबोधयति। इसलिए हम समझ पाएंगे। यावत्पर्यन्तं भगवत् प्रकाशः अस्मत् कृते न भवति तावत्पर्यन्तं वयं प्रपञ्चे विद्यमानानां पदार्थानामपि वस्तुस्थितिरूपं स्वरूपं न अवगन्तुं शक्नुमः। क्योंकि नहीं तो क्या है, सब पैसा ही है, सब ऐश्वर्य है, सब सोना ही है, ऐसा उसके पीछे पड़ जाते हैं। परंतु यदा भगवत् स्वरूप अवगतिः तत्प्रकाशः भवति, नाम तत्प्रकाशेन वयं प्रपञ्चम् अवलोकयामः, तदानीम् अस्माकं तमः अंधकारः अपहृतः भवति। यः नः, नः माने अस्माकं, अस्माकं नः है ना, इसमें दोनों मिल जाते हैं, आप और हम सब। अस्माकं सर्वेषां तमः यः ह्रियात्। क्यों? सत्य और धर्म का दृष्टये तमः हरणम्। कौन सा सत्य है, कौन सा धर्म है, इन दोनों का दर्शनम। सत्य धर्म एक दृष्टये, हमें और कुछ नहीं होनी चाहिए। सत्यम किम अस्ति, धर्म रूपेण यद् वर्तते तयोः दर्शनम अस्मत् कृते भवेत्। यत् सत्यम स एव धर्मः, यः धर्मः स एव सत्यः। सत्य धर्मैक दृष्टये यः नः तमः ह्रियात् असौ सः पुरुषः भगवान् ईश्वरः जयति। तत्र अन्वयः। असौ यः पुरुषः पूषा येन व्याप्तमिदं जगत् स ईशः सत्यधर्मैकदृष्टये नस्तमो ह्रियात्। जय श्री स्वामिनारायण। अग्रे भाष्यस्य अवतारिका तदग्रिमे वर्गे आलोकयामः। इयम् उपनिषत् उपदेशरूपा, उपदेशश्च ब्रह्मविद्यामधिकृत्य तदग्रिमे वर्गे आलोकयामः। जय श्री स्वामी।